प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि। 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 प्राणलिङ्गे
आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि
प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे
शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि प्राणलिङ्गे आत्मलिङ्गे शिवशक्तिरूपेण तत्त्वमसि।